ॐ योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यम्। अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ शान्तिः शान्तिः शान्तिः। परमश्रद्धेयाः परमपूज्याः प्रातस्मरणीयाः एतस्य प्रभासतीर्थस्य अधिष्ठातारः प्रथमज्योतिर्लिङ्गाः भगवन्तः श्रीसोमनाथचरणाः भगवन्तः पुराणपुरुषोत्तमाः अस्माकं सद्गुरवः पूज्याः गुरवः शास्त्रप्रणयिनः विद्याव्यासङ्गिनः श्रवणभक्तिनिष्ठाः रसिकाः भावुकाः भवन्तः सर्वेऽपि सज्जनाः स्वजनाः। भगवतः पुराणपुरुषोत्तमस्य कृपाप्रसादेन विभोरवात्सल्येन भगवत्पादानां श्रीमच्छङ्कराचार्याणाम् अनुकम्पया अद्य पुनरेकवारं फाल्गुनमासे शुक्लपक्षे त्रयोदश्यां बुधवासरे एतदनुसारं मार्चमासस्य 12 दिनाङ्के 25-उत्तर-द्विसहस्रतमे वर्षे विद्याव्यासङ्गं कर्तुं शास्त्रचर्चां कर्तुं भगवत्पादानां वाणीं गातुं श्रोतुं च अस्माभिः अवसरः सम्प्राप्तः। इदमस्ति अस्माकं सर्वेषां परमं सौभाग्यम्। अत्रावसरे भवत्सु विराजमानं परमात्मानं नत्वा भवतां सर्वेषां स्वागतं कृत्वा पुनरेकवारं मङ्गलाचरणपूर्वकं सद्ग्रन्थं सेवयामः। सर्ववेदान्तसिद्धान्तगोचरं तमगोचरं गोविन्दं परमानन्दं सद्गुरुं प्रणतोऽस्म्यहम्। भगवत्पादानां कृपाप्रसादेन अस्माभिः ब्रह्मभावनायाः चर्चा क्रियते। या चर्चा अनुभूतेः विषयः किन्तु अनुभवः स्थूलजगति भवति, पश्चात् सूक्ष्मजगति अनुभूतिः भवति। तर्हि अत्र उक्तम् अस्थूलमित्येतदसन्निरस्य सिद्धं स्वतो व्योमवदप्रतर्क्यम् अतो मृषामात्रमिदं प्रतीतं जहीहि यत्स्वात्मतया गृहीतम् ब्रह्माहमित्येव विशुद्धबुद्ध्या विद्धि स्वमात्मानमखण्डबोधम्। तर्हि अत्र श्लोकेऽस्मिन् ब्रह्माहमित्येव विशुद्धबुद्ध्या, एका विशुद्धा बुद्धिः, या बुद्धिः अखण्डब्रह्मणः चिन्तनं कर्तुं क्षमा भवेत्, समर्था भवेत्। अपरोक्षानुभवः कर्तव्यः अस्ति चेत् तैलधारया यथा अखण्डितता चलति तद्वत् तैलधारया तैलधारवत् अखण्डम् एकं चिन्तनं कर्तव्यमस्ति यद् अहं ब्रह्मणः ब्रह्म मम। भगवत्पादानां श्रीमच्छङ्कराचार्याणां नैके ग्रन्थाः सन्ति। तत्र अपरोक्षानुभूतिः एतादृशोऽपि एकः ग्रन्थः समुपलभ्यते। अत्र तदेव उक्तं वर्तते यद् अपरोक्षानुभवः कर्तव्यः, यत् सत्स्वरूपमस्ति
एवं च शास्त्रेषु निर्दिष्टं ज्ञानं यदस्ति तद्ज्ञानं क्षणिकं मास्तु, श्मशानवैराग्यवत् मास्तु, तस्य ज्ञानस्य अखण्डस्मृतिः कर्तव्या। एवं च तादृशं यद्ज्ञानम् अस्ति, यद्ज्ञानम् अखण्डस्मरणे तिष्ठतु, तद्ज्ञानं किं? तर्हि तद्ज्ञानमस्ति तत्त्वमसि वा अहं ब्रह्मास्मि। अखण्डबोधम् इति अत्र उक्तम्। अत्र बोधशब्दस्यापि अर्थः ज्ञानमेवास्ति। श्रीमद्भागवत महापुराणे महात्म्ये अपि आगच्छति बोधवैराग्यौ इति एकः शब्दः आगच्छति। तर्हि तत्रापि बोधशब्दस्य एकः अर्थः ज्ञानमेवास्ति, ज्ञानवैराग्यौ। अत्रापि तथैव उक्तम्, अखण्डबोधम्। वर्तमानकालेपि अस्माकम् एकं ज्ञानम् अखण्डमस्ति। तद्ज्ञानं किं? देहोऽहम्। यावत् कालपर्यन्तं देहात्मबुद्धिः भवति तावत् कालपर्यन्तं देहस्यापि ज्ञानम् अखण्डं भवति। अखण्डं नाम विना खण्डं, विना विभक्तं। प्रातःकाले जागरणं भवति, ततः आरभ्य रात्रौ शयनं भवति, तावत् पर्यन्तं देहविषयकम् अस्माकं यद् ज्ञानम् अस्ति तद्ज्ञानम् अखण्डं तिष्ठति, आदिनं तिष्ठति। तर्हि प्रातःकालादारभ्य अस्माभिः देहोऽहम् इत्यस्य अनुभवः क्रियते। अत्र बाधा नास्ति, भवतु, देहोऽहम् इत्यस्यापि अनुभवः भवतु, आदिनं चलति। किन्तु द्वितीयस्तरम् आगच्छति बुद्ध्यहम्, अहं बुद्धिः। तत्सोपानमपि आरोहणीयं। ततः तृतीयं सोपानम् आगच्छति यत् नाहं देहः नाहं बुद्धिः अपितु अहं शुद्धचैतन्यम्। एतादृशः कश्चित् अनुभवः कर्तव्यः भवति। अस्माभिः प्रतिदिनम् एकस्मिन् सोपाने एव स्थीयते, एकस्मिन् सोपाने न स्थातव्यम्, आरोहणं कर्तव्यम्। यात्रा प्रतिदिनम् अग्रे सारणीया भवति। अद्य अहं यत्र अस्मि, श्वः अहं ततः उपरि भविष्यामि। तद्वत् देहोऽहम् इत्यस्य अखण्डबोधः भवति चेत् भवतु, प्रारम्भदशायां तादृशः अपि बोधः रक्षणीयः, कर्तव्यः भवति। कदाचित् एतादृशः अखण्डबोधः देहोऽहम् इत्यस्य न क्रियते चेदपि भवति, किन्तु स्तरवृद्धिः भवतु पश्चात्। अत्र भगवत्पादाः कथयन्ति यदहं शुद्धचैतन्यमस्मि, अहं ब्रह्मतत्त्वम् अस्मि, अहम् आत्मतत्त्वम् अस्मि इत्यस्यापि बोधः कर्तव्यः भवति। न केवलं देहस्य, न केवलं बुद्ध्याः, न केवलम् अन्तःकरणस्य, अपितु अन्तिमं सोपानं यदस्ति सा यात्रा अपि कर्तव्या भवति। अतः अत्र भगवत्पादाः कथयन्ति यत् चिन्तनं कर्तव्यं, बोधः प्राप्तव्यः, अनुभवः कर्तव्यः, अनुभूतिर्भवतु, किन्तु तत्र प्रतिदिनं काचित् यात्रा भवतु। इदं जगत् अस्ति, तर्हि जगतः लक्षणं किं दत्तं? गच्छति इति जगत्। प्रतिदिनं जगत् चलति, प्रतिक्षणं चलति, प्रतिदिनं न, प्रतिक्षणं जगत् चलति। तर्हि इदं जडजगत् यदि प्रतिदिनं चलति चेत् त्वं तु चैतन्यमसि, तवापि यात्रा भवतु, तवापि यात्रा भवतु। तर्हि अस्माकमपि यात्रा प्रतिदिनं प्रगतिमयी भवति चेत् तस्य लाभः वर्तते, तस्याः यात्रायाः लाभः अस्ति। एवं प्रकारेण अत्र प्रोक्तं। ततः अग्रे भगवत्पादाः कथयन्ति मृत्कार्यं सकलं घटादि सततं
मृन्मात्रमेवाहितं तद्वत्सज्जनितं सदात्मकमिदं सन्मात्रमेवाखिलम् यस्मान्नास्ति सतः परं किमपि तत् सत्यं स आत्मा स्वयं तस्मात् तत्त्वमसि प्रशान्तममलं ब्रह्माद्वयं यत्परम्। शार्दूल विक्रीडितम् अत्र वृत्तम् अस्ति। आदौ एतस्य श्लोकस्य पदच्छेदः मृत्कार्यं सकलं घटादि सततं मृन्मात्रम् एव आहितं तद्वत् सज्जनितं सदात्मकम् इदं सन्मात्रम् एव अखिलं यस्मात् न अस्ति सतः परं किमपि तत् सत्यं सः आत्मा स्वयं तस्मात् तत् त्वम् असि प्रशान्तम् अमलं ब्रह्म अद्वयं यत् परम् इति पदच्छेदः। एतस्मिन् श्लोके भगवत्पादाः किं कथयन्ति एकेन उदाहरणेन स्पष्टं कुर्वन्ति। यथा घटः अस्ति, घटः मृण्मय घटः अस्ति, तर्हि तस्य घटस्य अस्माभिः स्वीकृतिः क्रियते यद् अयं घटः इति वयं वदामः। यदा घटं पश्यामः चेत् वयं वदामः अयं घटः, किन्तु तस्मिन् घटे मृत् व्यापकम् अस्ति। मृत्तिका, मृत्तिकया निर्मितः घटः अस्ति। इदानीम् अत्र द्वयोः चर्चा कर्तव्या भवति। अयम् एकः महत्वपूर्णः विषयः अस्ति, अतः सावधानेन श्रोतव्यम्। किमर्थं मृत्तिकायाः उदाहरणं दत्तं, किमर्थम् अत्र घटस्य उदाहरणं दत्तं? तर्हि गुजराती साहित्ये शरीराय अपि एकः शब्दः प्रयुक्तः अस्ति, मृत्तिका। शरीराय ग्रामीणजनाः ग्रामे वदन्ति, यदा कश्चित् जनः आगच्छति चेत् गुर्जरभाषायां ते वदन्ति ओ माटी, तर्हि एतादृशं सम्बोधनं क्रियते, आव माटी आव। तर्हि अत्र माटी इति किं? मृत्तिका। किमर्थम्? अन्ततो गत्वा एतस्य शरीरं मृत्तिकायाम् एव मिलति। पंचमहाभूतेभ्यः निर्मितम् इदं शरीरम् अधिककालं यावत् भूतले तिष्ठति। भूतले किम् अस्ति? मृत्तिका अस्ति। तर्हि एवं प्रकारेण अत्र पुनः इदं प्रोक्तं यत् अयं घटः मृत्तिका निर्मितः अस्ति। अत्र द्वौ विषयौ महत्वपूर्णौ स्तः। एकः विषयः अस्ति मृत्तिकया वा मृत्तिकायाः, मृत्तिकया इति तृतीया एकवचनं, मृत्तिकायाः इति पंचमी एकवचनं, घटः निर्मितः भवति। तर्हि किन्तु एवमेव मृत्तिकया वा मृत्तिकायाः घटः निर्मितः न भवति। तदर्थं कश्चित् एकः कुम्भकारः अपेक्षितः भवति, यः कुम्भकारः मृत्तिकायाः घटं निर्माति, घटं निर्माति। तर्हि एतस्मिन् विषये द्वे कारणे स्तः। यदा घटनिर्माणस्य कार्यं भवति तर्हि तस्य कारणमपि किमपि भवति, विना कारणं कार्यं न भवति। कार्यकारणयोः नित्यसम्बन्धः अस्ति।
तर्हि कार्यं किं? यद् दृश्यते तत् कार्यं। तर्हि घटः दृश्यते, किन्तु एतस्य घटस्य कारणं किं? तर्हि एतस्य घटस्य द्वे कारणे स्तः। एकं तु घटः अस्ति, कारणं मृत्तिका अस्ति, किन्तु मृत्तिकया एव स्वतः घटः न निर्मितः। एकः कुम्भकारः अस्ति, तेन मृत्तिकायां कश्चित् संस्कारः कृतः, काचित् यात्रा कृता, काचित् प्रक्रिया कृता, पश्चात् घटः निर्मितः। केन? कुम्भकारेण। तर्हि अत्र द्वे कारणे तयोः द्वयोः कारणयोः नाम अस्ति। किं? तर्हि मृत्तिकया घटनिर्माणं भवति इति कृत्वा मृत्तिका उपादानकारणम् अस्ति, एवं च कुम्भकारः निमित्तकारणम् अस्ति। द्वे कारणे प्रसिद्धे स्तः, उपादानकारणम् एवं च निमित्तकारणम्। उपादानकारणं नाम यद्विना संभावना नास्ति घटस्य। यदि मृत्तिका नास्ति चेत् घटः नास्ति, किन्तु द्वितीयं कारणमस्ति निमित्तकारणम्। कुम्भकारः नास्ति चेदपि घटः नास्ति, किन्तु कुम्भकारः अपि यदा घटं निर्मातुम् उपविशति चेत् सर्वादौ सः वदति यदि मृत्तिका भवति चेदहं घटनिर्माणं करिष्यामि, मृत्तिका नास्ति चेत्। अतः मृत्तिका उपादानकारणं भवति, कुम्भकारः निमित्तकारणं भवति। द्वितीयं, केनचित् जनेन कंठे आभूषणं धृतमस्ति, सुवर्णाभूषणं, तत्रापि तथैव भवति। शरीराय द्वितीयम् उदाहरणं, द्वितीयं संबोधनमपि तादृशमेव कृतं वर्तते। अतः द्वितीयम् उदाहरणं प्रायः संस्कृतवाङ्मये इदमेव दीयते। कारणं सर्वेषु शरीरेषु 84,00,000 याः योनयः सन्ति, तासु सर्वासु योनिषु मानवशरीरं श्रेष्ठं वर्तते इति कृत्वा तत्र एकः शब्दः प्रयुक्तः अस्ति, कलेवरम्। कलेवरम्। तर्हि मनुष्य एव सुवर्णाभूषणानि धरति। तर्हि सुवर्णमस्ति, सुवर्णं, तत् सुवर्णमस्ति उपादानकारणं, किन्तु तस्मात् सुवर्णात् आभूषणं निर्माति सुवर्णकारः। यथा कुम्भकारः कुम्भं करोति, तद्वत् आभूषणनिर्माणं कः करोति? स्वर्णकारः। तर्हि स्वर्णकारः भवति निमित्तकारणम्। द्वे उदाहरणे प्रसिद्धे स्तः। इदानीं तृतीयम् उदाहरणम्। अस्माकं शरीरम् अस्ति। यदि प्रश्नः क्रियते अयमपि एकः घटः, इदं शरीरमपि एकः घटः, तर्हि एतस्य घटस्य उपादानकारणं किं? निमित्तकारणं किम्? एतादृशः प्रश्नः भवति चेत् किं भवितुमर्हति? ध्यानेन शृण्वन्तु। एतस्य शरीरस्य निर्माणे उपादानकारणमस्ति पञ्चमहाभूतानि। अतः एव सर्वेषु पुराणेषु शास्त्रेषु यदा यदा शरीरस्य चर्चा चलति तदा तदा तत्र लिखितमस्ति देहोऽयं पाञ्चभौतिकः, पंचमहाभूतेभ्यः इदं शरीरं निर्मितम्। अतः पंचमहाभूतानि, न केवलम् इदं शरीरं, यस्य कस्यापि शरीरस्य, यस्य कस्यापि वस्तुनः उत्पत्तिः पंचमहाभूतेभ्यः भवति। किन्तु यदि अस्माभिः देहोहं देहोहं देहोहम् इति अनुभूतिः क्रियते, अनुभवः क्रियते इति रटनाभ्यासः अस्ति चेत् अस्माभिः आदौ अस्माकं शरीरस्य एव चर्चा कर्तव्या। कारणम् आदौ तु देहाध्यासः एव भवति। दैहिकं ज्ञानं पूर्णं भविष्यति चेत् आत्मविषयकं ज्ञानं भविष्यति। प्रथमं सोपानं तु देहः अस्ति, द्वितीयं सोपानं मनः, तृतीयं सोपानं बुद्धिः, चतुर्थं सोपानं
एवं प्रकारेण क्रमेण यात्रा चलति। मनोबुद्धि अहंकार चित्तानि नाहं तर्हि तत्र क्रमेण सर्वेषामपि आदौ निषेधः कर्तव्यः अस्ति, पश्चात् कस्यचित् एकस्य विषयस्य अन्वयः कर्तव्यः अस्ति। तर्हि अस्माकं शरीरमस्ति, अस्माकं शरीरस्य सर्वाधिकः अनुभवः अस्माकं पार्श्वे भवति इति कृत्वा आदौ अस्माकं देहस्य उपादानकारणविषये निमित्तकारणविषये चर्चा कर्तव्या भवति। तर्हि अस्माकम् एतस्य शरीरस्य उपादानकारणमस्ति पञ्चमहाभूतानि। एवं च एतस्य शरीरस्य निमित्तकारणं किं? पितरौ, माता च पिता च पितरौ, आभ्यां द्वाभ्यां समुत्पन्नोऽयं देहः। यथा कुंभकारेण समुत्पन्नोऽयं घटः, किन्तु मृत्तिका आसीत् तदा तेन घटः निर्मितः। तद्वद् महाभूतानि आसन्, पश्चात् देहोऽयं जातः पितृभ्यां। तर्हि तत्र निमित्तकारणं पितरौ स्तः, उपादानकारणं पञ्चमहाभूतानि सन्ति। उदाहरणत्रयं स्थिरं कर्तव्यं मनसि। एवं च अत्र एकः नूतनः विषयः आगच्छति पुनः, चतुर्थः। यथा मृत्तिका अस्ति चेत् उपादानकारणं वर्तते, कुंभकारः अस्ति निमित्तकारणम् अस्ति, पश्चात् सः घटं निर्माति। पञ्चमहाभूतानि सन्ति, उपादानकारणरूपाणि सन्ति। निमित्तकारणरूपेण पितरौ भवतः, पश्चात् देहोऽयं भवति। देहोऽयं जनितः, देहोऽयं लालितः, देहोऽयं पोषितः, देहोऽयं रक्षितः। पश्चात् तद्वत् सुवर्णमासीत् उपादानकारणं, स्वर्णकारेण आभूषणानि रचितानि निमित्तकारणम्। अतः स्वर्णकारः निमित्तकारणं, कुंभकारः निमित्तकारणं, पितरौ निमित्तकारणम्। उपादानकारणं किं? तर्हि मृत्तिका, सुवर्णं, पञ्चमहाभूतानि। तद्वत् परमात्मना इदं जगत् सृष्टम्, एतत् जगद् रचितं। तर्हि एतस्य जगतः उपादानकारणं किं? निमित्तकारणं किं? तर्हि अत्र उक्तमस्ति निमित्तोपादानकारणम् ईश्वरः। उपादानकारणमपि ईश्वरः, निमित्तकारणमपि ईश्वरः। महत्वपूर्ण अयं विषयः अस्ति। अतः ध्यानेन श्रोतव्यं। भगवत्पादाः एतस्मिन् विषये वदन्ति, कथयन्ति च। निमित्तोभय उपादानकारणं, निमित्तोपादानकारणम् ईश्वरः। जगत् निर्माण विषय। अतः परमात्मना जगत् निर्मितम् इति न। परमात्मा तथा न कथयति यदहं जगत् रचितवान् इति भगवान् न कथयति। जगत् रूपेण अहं स्वयं निर्मितः। मम आविर्भावः जातः जगद् रूपेण। अतः उपादानकारणमपि ईश्वरः, निमित्तकारणमपि ईश्वरः। तर्हि एवं प्रकारेण अत्र उक्तं मृत्कार्यं सकलं घटादि सततं मृन्मात्रमेवाहितं। मृन्मात्र न केवलं घटः, अपितु मृत्तिकया वा मृत्तिकायाः यानि पात्राणि रचितानि सन्ति तेषां सर्वेषामपि पात्राणां निमित्तकारणमस्ति कुंभकारः, यः पात्राणि निर्माति। तद्वत् न केवलं कंठस्य आभूषणं भवति सुवर्णात्, अपितु हस्तस्य कङ्कणमपि भवति, कङ्कणं, चूडामणि अपि भवति, नूपुरमपि भवति। एवं प्रकारेण यानि यानि आभूषणानि भवन्ति, कवचं, कुण्डलं, यत्किमपि भवति, किन्तु तेषां सर्वेषामपि आभूषणानाम् उपादानकारणं तु एकं सुवर्णमेव भवति। आभूषणानि भिन्नानि भिन्नानि सन्ति, किन्तु तानि आभूषणानि सुवर्णस्य सन्ति इति तु सुवर्णपदं तु सर्वत्र आगच्छति। यत् सुवर्णस्य चूडामणिः, सुवर्णस्य कुण्डलं, सुवर्णस्य मुकुटम्, एवं प्रकारेण सुवर्णं तु सर्वत्र आगच्छति। अतः उपादानकारणं सर्वत्र भवति। स्वर्णकारः सदा सर्वत्र न आगच्छति, किन्तु तस्य निर्माता कश्चिदस्ति।
सुवर्णात् आभूषणं निर्मितं केन स्वर्णकारेण तर्हि एतस्य आभूषणस्य निमित्तकारणमस्ति सुवर्णकारः। तद्वत् तस्मिन् विषये यथा अधिकं वक्तव्यं न भवति तद्वदत्रापि अस्माकं जन्मजातं शरीरमस्ति, सर्वेपि पश्यन्ति यदयं जनः गच्छति चेत् शरीरं प्राप्तं चेत् एतस्य शरीरस्य उपादानकारणं पञ्चमहाभूतानि सन्ति। एतस्य देहस्य निमित्तकारणमपि कौश्चित् पितरौ स्तः। कारणं त्रिविधा सृष्टिः वर्तते, मन्त्रसृष्टिः, मानससृष्टिः, मैथुनसृष्टिः। किन्तु वर्तमानकाले तु सर्वत्र मैथुनसृष्टिरेव दृश्यते। अतः कयोश्चित् द्वयोः सङ्गमेन एतस्य देहस्य आविर्भावः जातः चेत् एतस्य देहस्य कौचित् पितरौ स्तः, अर्थात् काचिदेका माता भवति, कश्चिदेकः पिता भवति। किन्तु तौ द्वौ एतस्य शरीरस्य निमित्तकारणमेव। किन्तु एतस्य सम्पूर्णस्य जगतः उपादानकारणमपि ईश्वरः अस्ति, निमित्तकारणमपि ईश्वरः अस्ति। यथा कुंभं दृष्ट्वा कश्चित् कुंभकारः कथयति यद् मया अयं कुंभः निर्मितः। किन्तु यदि पृच्छा क्रियते विना मृत्तिकां कथं कुंभं निर्मातुं शक्यते, तर्हि कुंभकारः कथयति मृत्तिका आसीत् किन्तु घटनिर्माणं मया कृतम्। अत्र जगद्विषये परमात्मानं विना अन्यः कश्चिदपि तादृशं वक्तुं न शक्नोति। कदाचित् ईश्वरेण उपादानकारणरूपेण जगत् निर्मितं, किन्तु तत्र निमित्तकारणम् अहमस्मि इति वक्तुं न कोऽपि शक्नोति। अतः एतद् मनसि धर्तव्यं यत् जगतः उपादानकारणमपि ईश्वरः, जगतः निमित्तकारणमपि ईश्वरः। अतः निमित्तोपादानकारणम् ईश्वरः। अतः अत्र उक्तं सततम्, एतत् सततं स्मर्तव्यम्। अत्र एकमेव उदाहरणं दत्तमस्ति, मृत्कार्यं सकलं घटादि सततम्। अत्र घट इति उपलक्षणवृत्त्या एकस्य घटस्य उल्लेखः क्रियते, नान्यथा मृत्तिकायाः बहूनि पात्राणि भवन्ति। स्थालिका अपि भवति, पञ्चपात्राणि अपि भवन्ति, चषकः भवति, शरावः भवति, कलशः भवति, यानि यानि पात्राणि भवन्ति तेषां सर्वेषामपि पात्राणां निमित्तकारणरूपेण कश्चिदेकः कुम्भकारः एव भवति। किन्तु घटः इति एकं प्रसिद्धम् उदाहरणं। यदस्माकं शरीराय अपि यथा माटी इति संबोधनं क्रियते तद्वदस्माकं शरीराय घट इति संबोधनं क्रियते। मारा घटमा बिराजता श्रीनाथजी, तर्हि तत्र अयं घटः, अयं देहः। नवरात्रि समये यथा अस्माकं गृहे एकः कुम्भः आगच्छति, पश्चात् तस्मिन् कुम्भे एकः दीपः स्थाप्यते, तस्य दीपस्य प्रकाशः विविधेभ्यः छिद्रेभ्यः आगच्छति। तर्हि तत्रापि यः घटः अस्ति सः घटः किं सूचयति? अस्माकं देहस्यैव प्रतीकरूपः सः घटः वर्तते। कारणम् अस्माकं शरीरेपि 9 छिद्राणि सन्ति। एतस्मिन् शरीरे आत्मारूपः कश्चिदेकः दीपः अस्ति, आत्मरूपः दीपः अस्ति। तस्य दीपस्य प्रकाशेन कर्णौ शृणुतः, नेत्रे पश्यतः, पादौ चलतः, मुखं वदति, जिह्वा आस्वादनं करोति, जिह्वा वदति, एतत् सर्वं भवति। प्रकाशः अस्ति कस्य? दीपस्य। सः दीपः कः? आत्मदीपः इति कृत्वा भगवान् बुद्धः किं कथयति? आत्मदीपो भव, अपदीपो भव, त्वम् एव तव दीपो भव। तर्हि दीपस्तु जातः, आत्मा तु अस्माभिः न सृज्यते। तर्हि अस्माकं शरीरे दीपः तु अस्ति, किन्तु इदानीम् अवशिष्टं कार्यं किम् अस्ति? तस्य दीपस्य यः प्रकाशः अस्ति तस्य प्रकाशस्य अनुभवः कर्तव्यः अस्ति। अनुभवः न क्रियते चेदपि प्रकाशस्तु वर्तते एव। आत्मनः कृपाप्रसादेन अहं शृणोमि, आत्मनः कृपाप्रसादेन अहं वदामि, आत्मनः कृपाप्रसादेन अहं पश्यामि। एतादृशं न उच्यते चेदपि एतत् सर्वं तु भवत्येव, किन्तु सहजतया भवति इति कृत्वा वयं तस्य मूल्यं न कुर्मः। किन्तु यः बधिरः अस्ति सः जानाति कर्णयोः किं महत्त्वम्।
यः प्रज्ञाचक्षुः अस्ति सः जानाति यद् नेत्रयोः किं महत्त्वम्। अस्माभिस्तु सम्पूर्णं शरीरं प्राप्तमस्ति इति कृत्वा अस्माभिः प्रतिदिनं एतस्य मूल्यं न क्रियते, अत्र ध्यानं न दीयते, एतस्य दीपस्य प्रकाशः नानुभूयते। भगवत्पादाः तत् कथयन्ति यत् तस्य अनुभवः कर्तव्यः, तस्य अनुभूतिः कर्तव्या इति कृत्वा मृत्तिका अयमपि शब्दः शरीराय प्रयुक्तः वर्तते। गुर्जरभाषायां बहु उत्तमः प्रयोगः कृतः वर्तते। अस्माभिः बहुधा एतत् श्रुतमस्ति, हे माटी आव, माटी आव। तर्हि बहु उत्तमं सम्बोधनमस्ति तत्। कारणम् अन्ततो गत्वा इदं शरीरं तत्र मृत्तिकायामेव मिलिष्यति। भवतु पञ्चमहाभूतेभ्यः इदं शरीरं निर्मितं, किन्तु अधिकः कालः अस्माभिः कुत्र यापितः? आकाशे, वायौ, अग्नौ, जले, न भूतले। भूतले किमस्ति? मृत्तिका। तर्हि मृत्तिकायामेव अस्माकं सम्पूर्णं जीवनं व्यतीतं भवति इति कृत्वा एतस्मै मृत्तिका इति सम्बोधनं वर्तते। तद्वत् पुनः द्वितीयं सम्बोधनं यस्मात् यथा मृत्तिकया शरीरं घटः निर्मितः तद्वत् पञ्चमहाभूतेभ्यः देहः निर्मितः इति कृत्वा देहाय अपि घटशब्दः अस्ति। अयं घटः। तद्वत् सर्वेषु शरीरेषु इदं श्रेष्ठं शरीरमस्ति इति कृत्वा कलेवरम्। अतः एतस्मै शरीराय सुवर्णमपि एकं सम्बोधनमस्ति। यथा धातूनामस्मि काञ्चनं, सर्वेषु धातुषु सुवर्णं श्रेष्ठं, तद्वत् सर्वेषु शरीरेषु मानवदेहः श्रेष्ठः, अतः सुवर्णम्। अतः कथनस्य तात्पर्यं यदि एतस्मै शरीराय मृत्तिका इति सम्बोधनं कर्तव्यमस्ति चेदपि सत्यं, घटः सम्बोधनं कर्तव्यमस्ति चेदपि सत्यं, सुवर्णमिति सम्बोधनं कर्तव्यमस्ति चेदपि सत्यं, किन्तु यत्किमपि सम्बोधनं क्रियते तस्य अनुभवः अस्माभिः कर्तव्यः भवति। अनुभवः न कृतः तेभ्यः अपि इमानि सम्बोधनानि तु भवन्ति एव, किन्तु सम्बोधनस्य तात्पर्यं किम् अस्ति तद् ज्ञेयं भवति। ग्रामीणजनाः वदन्ति आव माटी आव, ते तु प्रायः जानन्ति, कारणं ते भवतु शास्त्राणि न पठितवन्तः, किन्तु एतस्य पृष्ठे यद् हार्दतत्त्वम् अस्ति तत्तु ते जानन्ति। विना शास्त्राणि अधीत्य अस्माभिः शास्त्राणि पठित्वा एतेषां सर्वेषामपि सम्बोधनानां मूलं तात्पर्यं किम् अस्ति तत् तात्पर्यम् अस्माभिः ज्ञेयं भवति। तर्हि अत्र पुनरेकवारं भगवत्पादाः कथयन्ति यत् मृत्तिकायाः यानि यानि पात्राणि निर्मितानि सन्ति तानि सर्वाण्यपि पात्राणि, तेषां सर्वेषामपि पात्राणां प्रतिनिधित्वं करोति घटः। अत्र घटस्य उदाहरणं किमर्थं दत्तं वा शास्त्रेषु घटस्य एव उदाहरणं किमर्थं दीयते? तर्हि मृत्तिकायाः येषां पात्राणां निर्माणं भवति, यानि पात्राणि निर्मीयन्ते तेषां सर्वेषामपि पात्राणां प्रतिनिधित्वं करोति कश्चिदेकः घटः। तद्वत् 84,00,000 योनयः सन्ति, किन्तु तासां सर्वासामपि योनिनां प्रतिनिधित्वं करोति मानवदेहः इति कृत्वा अस्माभिः उच्यते यत् पिण्डे तद् ब्रह्माण्डे। एवमेव न वदामः, अन्ये जीवाः वक्तुं न प्रभवन्ति। अत्र पिपीलिकाः सन्ति वा, मशकाः स्युः वा, कुक्कुरः अस्ति वा, धेनुः अस्ति वा, मर्कटः अस्ति, अन्ये ये केचन जीवाः सन्ति, किन्तु ते तथा वक्तुं न प्रभवन्ति यत् पिण्डे तद् ब्रह्माण्डे। किन्तु तेषां सर्वेषां प्रतिनिधिरूपेण मानवदेहः वदति, कश्चित् मनुष्यः वदति यत् पिण्डे तद् ब्रह्माण्डे। तर्हि यत् पिण्डे इत्यत्र पिण्डशब्दस्य अर्थः देहः भवति, किन्तु न केवलं मानवदेहः इति भवति, अपि तु सर्वेषु शरीरेषु सर्वेषु देहेषु आत्मतत्त्वं समानमस्ति इति कृत्वा तानि सर्वाण्यपि शरीराणि ब्रह्माण्डस्य प्रतिनिधित्वं कुर्वन्ति। तर्हि यत् पिण्डे तद् ब्रह्माण्डे न केवलं मानवशरीराय। परमात्मना ममैवांशो जीवलोके इति उक्तं, तर्हि जीवलोके एकस्मै जीवाय एव इदं वाक्यम् उच्चारितं तादृशं नास्ति। यावन्तः जीवाः सन्ति, यावन्ति शरीराणि सन्ति, यावन्तः देहाः सन्ति, तेभ्यः सर्वेभ्यः उक्तं वर्तते यद् अयं मम अंशः, अयं मम अंशः, अयं मम अंशः। किन्तु परमात्मना यदुक्तं तत् पुनः दृढपूर्वकम् अन्यस्मै कथयितुं क्षमः मानवः एकः एव। स एव वक्तुं जानाति यद्
सर्वेपि जीवाः परमात्मनः अंशभूताः सन्ति इति मानवः कथयति। अन्ये जीवाः तथा न वक्तुं प्रभवन्ति। तर्हि यत्पिण्डे तद् ब्रह्माण्डे इति सर्वेभ्यः शरीरेभ्यः उक्तं वर्तते, किन्तु विशेषतः अस्माभिः तद्वाक्यं स्वीकर्तव्यं। मम पिण्डे यदस्ति तदेव ब्रह्माण्डे अस्ति। कारणं निमित्तकारणम् उपादानकारणम् उभयमपि ईश्वरः एकः एव वर्तते। अतः सर्वेषामपि पात्राणां यथा प्रतिनिधित्वं घटः करोति तद्वत् सर्वेषामपि शरीराणां नेतृत्वम् एकं करोति मानवदेहः, प्रतिनिधित्वं करोति मानवदेहः। अतः मानवः सर्वेषामपि ध्वनिं निष्कासयितुं शक्नोति। मशकः कथं वदति, मशकस्य ध्वनिः कीदृशः भवति, वानरः कीदृशं वदति, तद्वत् काकः केन प्रकारेण वदति। तर्हि सर्वेपि ध्वनयः मनुष्यमुखात् निर्गच्छन्ति। सिंहः कथं गर्जति चेत् मनुष्यः तथैव वक्तुं जानाति। पिकः कोकिलः कथं वदति तदपि मनुष्यः वक्तुं जानाति। किन्तु यदि पिकाय कोकिलाय तादृशः प्रश्नः क्रियते यद् काकः कथं वदति श्राव्यताम्, चटका कथं वदति श्राव्यताम्, किन्तु मनुष्याय यदि पृच्छा क्रियते, मनुष्यं यदि पृच्छामः चटका केन प्रकारेण वदति, कीदृशं वदति चेदस्माभिः उच्यते, तादृशः ध्वनिः निष्कास्यते। काकः केन प्रकारेण वदति। बाल्यावस्थायां यदा वयं बालकाः आसन् तस्मिन् समये केचन अतिथयः गृहे आगच्छन्ति चेत् बालकाय तत्सर्वं पाठितं भवति। श्लोकाः मन्त्राः पाठिताः स्युः, तान् वदति चेत् उत्तमं, किन्तु एतेषां पक्षिणां विषये पशूनां विषये एव पृच्छा क्रियते। कुक्कुरः कथं वदति चेत् बालकः कुक्कुरवत् पुनः तत्र भसति। सिंहः कथं गर्जति, सिंहवत् पुनः सः बालकः। तर्हि केन कारणेन एते ध्वनयः बहिरागच्छन्ति। कारणं सर्वेषामपि प्राणिनां प्रतिनिधित्वं मनुष्यः करोति इति कृत्वा सर्वेपि ध्वनयः तत्र सन्ति। नदी प्रवहति, केन प्रकारेण प्रवहति। समुद्रः उच्छलति, केन प्रकारेण उच्छलति। सर्वेपि ध्वनयः सन्ति मानवशरीरे। अस्माभिः उच्यते, किन्तु नदी कथं प्रवहति इति समुद्रः न वदति। समुद्रः केन प्रकारेण उच्छलति इति नदी न जानाति। मनुष्यः सर्वेषां प्रतिनिधित्वं करोति इति कृत्वा विराट पुरुषस्य वर्णनं शास्त्रेषु यत्र यत्र निर्दिष्टमस्ति तत्र तत्र मनुष्यदेहस्य मानवदेहस्य एव चर्चा कृता वर्तते। अतः सर्वेषु शरीरेषु मानवदेहः श्रेष्ठः, मानवशरीरं श्रेष्ठम् इति कृत्वा सर्वेषामपि घटानाम् उपादानकारणं मृत्तिका एव भवति। यथा सर्वेषामपि पात्राणां प्रतिनिधित्वं घटः करोति तद्वत् सर्वेषां शरीराणां प्रतिनिधित्वं मानवशरीरं करोति। यथा मृत्तिकया तत् सः घटः निर्मितः भवति तद्वद् पञ्चमहाभूतेभ्यः इदं शरीरं निर्मितं। किन्तु केनचित् कुम्भकारेण घटः निर्मितः तर्हि तत्र निमित्तकारणमस्ति। अत्रापि कश्चित् निमित्तकारणमस्ति पितरौ, किन्तु जगद्विषये तादृशः प्रश्नः नास्ति। भगवत्पादाः कथयन्ति एतस्य विषयस्य चिन्तनं नैरन्तर्येण भवतु। यद् एतस्य जगतः निमित्तकारणमपि सः अस्ति, उपादानकारणमपि सः अस्ति। तर्हि इत्थं यदि चर्चा चलति चेत् एतस्मिन् श्लोके मृत्तिकायाः उदाहरणं दत्वा इदमेव स्पष्टं कृतं वर्तते यत् ब्रह्मतत्त्वं प्रशान्तम् अस्ति, तस्य अनुभवः कर्तव्यः। अस्तु, इयं यात्रा एवं प्रकारेण चलेत् इति भावनया पुनः अद्य इदं सत्रं भगवच्चरणयोः समाप्यते। धाराप्रवाहेण कदाचित् बहूनां विचाराणां बाहुल्यं भवति इति कृत्वा धाराप्रवाहेण कदाचित् किमपि उच्यते चेत् तत्र स्खलनं भवति वा काश्चन त्रुटयः भवन्ति चेत् क्षन्तव्योऽयं जनः, किन्तु प्रायः अस्माभिः सावधानेन उच्यते। किन्तु विषयाः तादृशाः भगवत्पादैः यत्र निर्मिताः सन्ति इति कृत्वा अयं प्रवाहः स्वतः एव आगच्छति, न जाने कुतः आगच्छति। अस्तु, द्वाभ्यां श्लोकाभ्यां सत्रमिदं समर्प्यते। धर्मस्य विजयो भूयाद् धर्मस्य पराभवः, प्राणिनां चैव सद्भावः भूयाद् विश्वस्य मङ्गलम्। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः।
ॐ